ଆଜ୍ଞା, ଜୟ ଜଗନ୍ନାଥ। ହରି ବୋଲ, ହରି ହରି ବୋଲ, ହରି ହରି ବୋଲ। ହରି ବୋଲ, ହରି ହରି ବୋଲ, ହରି ହରି ବୋଲ। श्रीगुरुभ्यो नमः। हरिः ओम्। वन्देऽहं मङ्गलात्मानं भासत्वं वेदविग्रहम् याज्ञवैक्यं मुने श्रेष्ठं कृष्णं हरिहरप्रभो जितेन्द्रियं जितक्रोधं सदा ध्यानं परायणम् आनन्दं निलयं वन्दे योगानन्दमुनीश्वरम्। अस्यायरासोदमावरित्रा अत्यन्धो मासो अग्नाय पावकाः स्वेजे चायस्पात्रासो रन्सोमाः आरायो धूमके तापो मातायोता ओपर्यावि प्रदन्ते यखवे स्वं दवम् द्रोसे सुवरचाः अयामिह प्रथमोऽध्याये। ହରି ବୋଲ, ହରି ହରି ବୋଲ, ହରି ହରି ବୋଲ। हेरस्मा आदित्योतारण्य सादयन्त मुहूर्तानं दिवाः अग्नरवृत्राणि जङ्घानत्सामिद्धस्तुकुर आहूतः विश्वे विश्वाम्यङ्मत्मगणाय देशे नोपाधिं ते य आनटशोचेरे देवातो सौम्यं मधुवायो दत्यादक्यपता अबेहुतं वासं देवं वाहन्ति केतवाः दृशे विश्वाय सूज्यम्।